ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। कृपया नया सत्र अल्पाक्षरम् असंदिग्धम् अल्पाक्षरम् असंदिग्धम् सारवत् विश्वतोमुखम् सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। सूत्रं सूत्रविदो विदुः। सूत्रविदः इति युक्ते सूत्रं वेत्ति इति सूत्रविदः, तदपि समासः एव, उपपदसमासः। सूत्रं ये सूत्रं जानन्ति ते सूत्रविदः। तेषां मतेन सूत्रस्य लक्षणम् एतावत् भवति, षड् लक्षणं भवति, अल्पाक्षरम् असंदिग्धम् इति। विदुः इत्युक्ते किं? विदुः अस्मिन् श्लोके विदुः पदमस्ति किल? तस्य अर्थः किम्? विदुषः इति वा? न न न, विदुः तु क्रियापदमेव, क्रियापदम्। वेत्ति वित्तः विदुः, विदुः इत्युक्ते जानन्ति इत्यर्थः। विद् धातु। ओ, ये जानन्ति ते विदुः इति वा? न न न, विदुः क्रियापदं। विदुः अस्तु। इस् इक्वल् टु जानन्ति। अस्तु महोदय। सूत्रविदः प्रथमा विभक्ति बहुवचनं। सूत्रवित्, सूत्रविदौ, सूत्रविदः, सूत्रविदः सूत्रं विदुः, सूत्रविदः कर्तरिपदं, सूत्रं कर्मपदं, विदुः क्रियापदं। विदुः इस् इक्वल् टु जानन्ति इत्यर्थः। अस्तु। अतः सूत्रविदः सूत्रलक्षणानि एतावत् जानन्ति, अल्पाक्षरम् असंदिग्धम् इति। अवगच्छन्ति? आं महोदय। इदानीं रटन्तु नागेश्वरसूत्राणि। अयुन् ऐवुण् ऋलक् ऋलक् ए ओङ् ए ओङ् ऐ औच्
ऐ औच् हयवरट् हयवरट् लण् लण् ञमङणनं ञमङणनं जभै जभै घढधष् घढधष् जबगडदश् जभगढधष् खफछठथ चटतौ खफ चठथ चटतौ कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि महेश्वरात् आगतानि एतानि सूत्राणि तेषां नाम एव माहेश्वरसूत्राणि अथवा शिवसूत्राणि अथवा प्रत्याहारसूत्राणि अक्षरसमाम्नायम् इति अन्यनामपि अस्ति। इदानीं शिक्षासूत्राणि अकुगविसर्जनीयानां कण्ठः अकुहविसर्जनीयानां कण्ठः इचुयशानां तालु इचुयशानां तालु ऋटुरषाणां मूर्धा ऋतुरषाणां मूर्धा लुतुलसानां दन्ताः लितुलसानां दन्ताः उ उ उपध्मानीयानाम् ओष्ठौ ऊपु उपध्मानीयानाम् ओष्ठौ ञमङणनानां नासिका च ञमङणनानां नासिका च एदैतोः कण्ठतालु एदैतोः कण्ठतालु ओदौ तोगो कण्ठ ओष्ठम् ओदौतोः कण्ठ ओष्ठौ ओष्ठम् बकारस्य दन्त ओष्ठम् वकारस्य दन्त ओष्ठं जह्वामूलीयस्य जह्वामूल्यम् जिह्वामूलीयस्य जिह्वामूल्यं नासिका अनुस्वारस्य नासिका अनुस्वारस्य एतत् कण्ठस्थं कृतं किम्? प्रायः महोदय एतानि एव मूलानि संस्कृत ज्ञानार्थं भाषा अथवा व्याकरण ज्ञानार्थं मूलानि। अत्र पश्यतु सर्वाणि अक्षराणि सन्ति। अत्र अकुविसर्जनम् अ अकारः अस्ति, कु व्यञ्जनानि अस्ति, अयोगभागः अपि सन्ति। अत्र वर्णाः त्रिविधाः भवन्ति। वर्णः इत्युक्ते वर्ण्यते प्रेर्यते इति वर्णाः त्रिविधाः भवन्ति। ते स्वराः व्यञ्जनानि अयोगवाहाः। स्वरः इत्युक्ते किं? स्वतन्त्रया उच्चार्यमाणाः वर्णाः स्वराः। तेषाम् उच्चारणार्थं व्यञ्जनानाम् अपेक्षा नास्ति। अस्ति वा नास्ति वा? नास्ति। स्वयमेव उच्चारणं कर्तुं शक्यते, किन्तु व्यञ्जनानाम् उच्चारणं स्वरैः सह एव भवति। स्वरैः सह एव तेषाम् उच्चारणं भवति व्यञ्जनानाम्। अतः एव अन्वक् भवति इति व्यञ्जनं स्वयं राजन्ते इति स्वराः। अयोगवाहः इत्युक्ते किम्? अयोगवाहः इत्युक्ते विसर्गः, अनुस्वारः, जिह्वामूलीयः, उपध्मानीयः ते स्वयं न तिष्ठन्ति। अतः अयोगवाहाः इति। एतत् सर्वं गतवर्गे अस्माभिः दृष्टं वा? आं महोदय दृष्टम्। एतदपि दृष्टं। स्वराः कति स्वराः सन्ति? 13 प्लुत स्वराः अपि अस्ति किल? प्लुतस्वराः अपि सन्ति,
तेषामपि संहत्य 22 स्वराः सन्ति। तेषां विना 13 ह्रस्व दीर्घ स्वरान् संहत्य 13 स्वराः सन्ति। स्वतन्त्रया उच्चार्यमाणाः स्वराः तेषां विभागः त्रिविधाः भवन्ति। ह्रस्वस्वरः, दीर्घस्वरः, प्लुतः इति। ह्रस्वः इत्युक्ते तेषाम् उच्चारणकालम् एकमात्रं भवति। एकमात्रकालेन उच्चार्यमाणाः ह्रस्वः, द्विमात्रेण उच्चार्यमाणाः, दीर्घः दीर्घस्वराः इति, त्रिमात्रेण अथवा अधिकेन मात्रेण उच्चार्यमाणाः स्वराः प्लुतस्वरः इति वयं जानीमः। तेषां स्वराणाम् अन्य अपि भेदः अस्ति। तत्तु स्वर अनुसारं। स्वर इत्युक्ते उदात्तः, अनुदात्तः, स्वरितः इति त्रिधा विभक्ताः भवति सन्ति स्वराः अपि। एते तु वेदे एव प्रसिद्धाः स्वराः। वेदेषु एतान् चिह्नद्वयेन दर्शयन्ति। तत् अस्माभिः दृष्टं गतवर्गे सहना भवति इति मन्त्रे दृष्टमेव। उदात्तः इत्युक्ते किम्? उदात्तः इत्युक्ते यस्य कोऽपि चिह्नं नास्ति अथवा ऊर्ध्वभागात् उच्चार्यमाणाः स्वराः उदात्ताः भवति। तेषां कोऽपि चिह्नं नास्ति। मन्त्रे, वैदिकमन्त्रे, वेदेषु कोऽपि चिह्नं नास्ति। नो मार्किंग, इट इज प्लेन, राइट? Yes or no? We saw that yesterday. Yes. महोदय। अधोभागे उच्चार्यमाणाः स्वराः अनुदात्तस्वराः भवति। तेषां कथं तस्य चिह्नं भवति? अंडरस्कोर। अक्षराणाम् अधः एका रेखा अस्ति। अक्षराणाम् अधः एका रेखा अस्ति। सहना भवतु स इति अक्षराणाम् अधः रेखा अस्ति किल? पश्यतु, अत्र दर्शयामि। आम्, अस्ति महोदय। तत् पश्यतु, सहना भवतु। पश्यति किम्? आम्, दृश्यते। अक्षराणाम् अधः रेखा अस्ति, तदेव अंडरस्कोर, आङ्ग्लभाषायाम् अंडरस्कोर। तत् स्वरस्य नाम, तस्य स्वरस्य नाम अनुदात्तस्वरः। अनुदात्तस्वरः। अनुदात्तस्वराणाम् उत्पत्तिः कथं भवति? अनुदात्त अधोभागे, अधोभागात् अधोभागेभ्यः तेषां निष्पन्नः भवति। समाहारः स्वरितः। स्वरितः इत्युक्ते पूर्णतया तेषाम् उच्चारणं भवति स्थानात्, उच्चारणस्थानात्। तेषामपि चिह्नमस्ति। वर्टिकल लाइन महोदय। उपरि, अक्षराणाम् उपरि एका रेखा अस्ति किल? तदेव स्वरितस्वराः इति। यदि उपरि रेखा अस्ति, द्विरेखा अस्ति चेत्, द्वे रेखा अस्ति चेत् तस्य नाम दीर्घस्वरितः इति। तस्य नाम दीर्घस्वरित। प्राधान्येन त्रिविधाः एव भवन्ति: उदात्तः, अनुदात्तः, स्वरितः। एतेषु एतानि चिह्नानि एव द्रष्टुं शक्यते: उदात्तः, अनुदात्तः, स्वरितः। स्वरितस्य एक इदमपि अस्ति, तदेव दीर्घस्वरितः इति। स्वरस्य विभाजनं वेदेषु उच्चारण स्थानात् दृष्ट्या तेषां विभाजनं भवति। पश्यतु, अत्र वेदोच्चारणे उदात्तादीनाम् अभिज्ञानं सुकरम्
सुकरं भवति वेद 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 उच्चारणे एतान् उदात्तादीनां वेदपुस्तकेषु दर्शयन्ति यथा उदात्तः उदात्तः इत्युक्ते अक्षराणाम् अधस्तात् उपरिष्टात् वा कोऽपि रेखा नास्ति रेखा न भवति यथा अ इ उ ते उदात्तस्वराः यदि अक्षराणाम् अधस्तात् अंडरस्कोर एषा रेखा अस्ति चेत् तेषां नाम अनुदात्तः इति अक्षराणाम् उपरिष्टात् वर्टिकल स्कोर उपरि रेखा अस्ति चेत् तेषां नाम स्वरितः इति अत्र पश्यतु कथं भवति तस्य तेषां रूपम् अ इ उ एतत्तु प्लेन् अस्ति किल कोऽपि रेखा नास्ति अत्र अतः उदात्तः अनुदातः इत्युक्ते अंडरस्कोर अस्ति अधस्तात् रेखा अस्ति किल अ इ उ तेषाम् उच्चारणम् अधोभागात् अधो भागात् उच्चारणस्थानात् उच्चारणं भवति स्वरितः इत्युक्ते उपरि अस्ति उपरि रेखा अस्ति स्पष्ट प्रतिपत्तये ऋक् एषा प्रदर्श्यते अत्र ऋग्वेद मन्त्रम् अस्ति पश्यतु अत्र अग्निमीले पुरोहितं यज्ञस्य देवभृद्विजम् एतावत् तेषाम् उच्चारणं भवति अग्नि इत्युक्ते अ तस्य नाम किम् अ उदात उदात्त उदात अकारः उदात अकारः मी अत्र मी अस्ति उपरि रेखा अस्ति तस्य नाम स्वरितः स्वरित स्वरित इकारः आम् पु उदात अनुदातः उदात उकारः अत्र ये अस्ति अग्निमीले ये अस्ति ववल् स्वरः तस्य नाम उदातः उदात एकार उदात एकारः अनुदात अकारः अंडरस्कोर अस्ति अनुदात अकारः उदात एकारः उकारः उ अस्ति अत्र उ अनुदात उकारः मी ई अस्ति तस्य नाम स्वरित इकारः एतावत् तेषां नाम अस्ति नाम वैदिकेषु दृष्टं चिह्न एतत् चिह्नं चिह्न द्रष्टुं शक्यते वैदिकमन्त्रेषु अत्र पश्यतु अन्य अपि स्वराणां विभाजनं भवति अन्य विभागः अपि भवति कथम् अत्र पश्यतु द्वाविंशतेः स्वराणाम् एकैकोऽपि उदात अनुदात स्वरितः इति त्रिविधः भवति इति उक्तमेव एवञ्च सर्वे स्वराः उदाताः अनुदाताः स्वरिताः इति च त्रिविधाः भवन्ति इति फलितार्थः एते त्रिविधाः अपि प्रत्येकं पश्यतु अत्र त्रिविधाः एते सर्वे अनुनासिकाः अनुनासिकाः च इति द्विविधाः भवन्ति अनुनासिकाः अननुनासिकाः अपि भवन्ति एवञ्च ह्रस्व दीर्घ प्लुतः इति फलितम् so how many divisions are there ह्रस्व दीर्घ प्लुत one division udata anudata swarita another division and one more division is what nasika anunasika ananunasika nasika iti itte kim नासिकया साहाय्येन उच्चार्यमाणाः स्वराः अनुनासिकाः मुखसहित नासिकया उच्चार्यमाणवर्णाः स्वराः अनुनासिकाः भवति अनु इत्युक्ते सह नासिकया सह अनुनासिका अकारस्य उच्चारणस्थानं किम् अकारस्य कंठः कंठः अनुनासिक अकारस्य उच्चारणस्थानं कंठ प्लस नासिका तस्य उच्चारणम् अ इति भवति वैदिके एव तेषां उपयोगम् अस्ति भाषायां नास्ति इदानीं भाषायां नास्ति अ इति
मन्त्रे अस्ति इति अनुनासिक अकार तद्वतेव अनुनासिक इकार अनुनासिक इकारस्य उच्चारणस्थानं तालु प्लस नासिका नासिका उकारस्य उ इति उकारस्य अनुनासिक उकारस्य उच्चारणस्थानं ओष्टम तदनन्तरं नासिका नासिका नासिकया सह उच्चार्यते आम्। यामागणनम् इति वर्ग पञ्चमवर्णः ते अपि अनुनासिकाः एव तत्तु व्यञ्जनानि तस्मिन् विषये वयम् इदानीं चर्चां न कुर्वन् वयं न कुर्मः केवलं स्वराः विषये अपि चर्चां कुर्मः इदानीम् अनुनासिकाः इति युक्ते मुखसहितनासिकया उच्चार्यमाणाः स्वराः अनुनासिकाः भवन्ति अनुनासिकस्वराः भवन्ति अनुनासिका इत्युक्ते नासिकां विना नासिकायाः साहाय्यं विना उच्चार्यमाणाः स्वराः अननुनासिकाः इति कथ्यते न अनुनासिका अननुनासिका नञ्च तत्पुरुष समासविषये किञ्चित् जानन्ति किम् पूर्वम् अपि उक्तं समास धर्मः अस्ति न धर्मः अधर्मः क्षरं न क्षरम् अक्षरम् आमयं न आमयम् अनामयम् ओ अनामयम् अस्तु महोदय तद्वतेव नासिका न नासिका अननुनासिका अनुनासिका नासिकायाः साहाय्यं विना नासिकां विना केवलं कण्ठादिना इति उच्चारणस्थानेभ्यः उच्चार्यमाणाः वर्णाः अननुनासिकाः भवन्ति नॉन नेजल इट इज नॉट नेजल अनुनासिका नेजल अननुनासिका नॉन नेजल ते के यथा अकारः अस्ति किल अ इ उ प्लेन अ इ उ कोऽपि किमस्ति अत्र नासिका अस्ति नासिका उच्चारणम् नासिका अस्ति किल अत्र नासिकायाः साहाय्यं भवति किम् अत्र न भवति केवलम् अ अस्ति अ इत्युक्ते कण्ठात् एव तेषां तस्य उच्चारणं भवति अकारस्य उच्चारणं केवलं कण्ठात् एव भवति नासिकायाः साहाय्यं न आवश्यकम् अत्र नासिका विना एव उच्चारितुं शक्यते अ इत्युक्ते कण्ठात् तस्य उच्चारणं भवति तद्वदेव इकारस्य उच्चारणस्थानं केवलं तालु एव तद्वदेव उकारस्य ओष्ठवेव नासिकां विना एव तेषाम् उच्चारणं भवति अतः एव तेषां नाम अननुनासिकाः इति अवगच्छति किम् आं महोदय इदानीं ह्रस्व दीर्घ प्लुत इति एकविभाजनं दृष्टम् अनन्तरम् उदात्त अनुदात्त स्वरित इति अन्यविभाजनमपि दृष्टमेव अनन्तरं नासिका अननुनासिका इति अन्यविभाजनमपि दृष्टम् इदानीं पश्यतु अकारः इति युक्ते मागेश्वरसूत्रे अयिवुन् अस्ति किल अयिवुन् ऋलृक् एवोङ् इति सर्वे स्वराः सन्ति अयिवुन् ऋलृक् एवोङ् अ इति युक्ते पूर्वं मया उक्तम् अ इति युक्ते किम् अकारात् दीर्घ अकारस्य प्लुत अकारस्य अपि किं ग्रहणं भवति तत्र आगच्छति अकारः इत्युक्ते आकारस्य अपि ग्रहणं भवति प्लुत अकारस्य अपि ग्रहणं भवति अकारः इत्युक्ते दीर्घ अकारः प्लुत अकारः कति स्वराः अत्र सन्ति अकारः इत्युक्ते कति स्वराः अकारं मध्ये अकारः दीर्घ अकारः प्लुत अकारः इति त्रीणि त्रयः सन्ति किल आं महोदय इदानीं पश्यतु अकार तु स्वरः एव तेषाम् उच्चारणदृष्ट्या अपि विभाजनं भवति ते के उदात्तः
अनुदातः स्वरितः किल उदातः अनुदातः स्वरितः किल आं महोदय। ह्रस्व अकारः उदात्तः भवितुं शक्यते न वा आम् ह्रस्व अकारः उदात्तः भवितुं शक्यते ह्रस्व अकारः अनुदातः भवितुं शक्यते ह्रस्व अकारः स्वरितः अपि भवितुं शक्यते तद्वत् एव दीर्घ अकारः उदात्तः भवितुं शक्यते दीर्घ अकारः अनुदातः अपि भवितुं शक्यते तद्वत् एव दीर्घ अकारः स्वरितः अपि शक्यते। संहत्य कति सन्ति किं महोदय? संहत्य कति कति स्वराः सन्ति अत्र आकार केवलम् आकारं वा? न ह्रस्व उदातः ह्रस्व अनुदातः ह्रस्व स्वरितः दीर्घ उदातः दीर्घ स्वरितः दीर्घ अनुदातः कति भवन्ति षट् प्लुत अकारः अपि अस्ति आम् प्लुत उदातः प्लुत अनुदातः प्लुत स्वरितः कति अत्र नव नव विधाः सन्ति अकारस्य विभाजनं किल आम् इदानीम् अकारस्य नासिकाद्वारा अपि विभाजनं भवति नासिका अननुनासिका यदि नासिका चेत् तेषामपि नव भवति 9 types will be there yes or no आम् महोदय। now 9 plus 9 18 अतः अकारस्य मागेश्वर सूत्रे अकारः इत्युक्ते 18 स्वराणां ग्रहणं भवति तद्वत् एव इकारः इत्युक्ते कति स्वराणां ग्रहणं भवति 18 इकारस्य इकारस्वराणां इकारस्य ग्रहणं भवति तद्वत् एव उकारस्यापि अवगच्छन्ति किम् आं महोदय। तद्वत् एव अत्र दत्तं पश्यतु अत्र टेबल अस्ति किल पश्यति किम् आं महोदय दृश्यते। वर्णाः स्वराः पश्यतु अत्र नासिकाकृतभेदः इत्युक्ते नासिकया स्वराणां भेदः कति भेदः सन्ति अनुनासिका नासिका इति एक भेदः सन्ति कालकृतभेदः ह्रस्वः दीर्घः इति प्लुतः इति त्रिविधं भवति स्थानभागकृतभेदः स्थानभागः इत्युक्ते उच्चारणस्थानं उदात्त अनुदात्त स्वरित इति त्रिविधं भवति अतः संहत्य कति स्वराः सन्ति प्रत्येकं स्वरस्य 2 into 3 6 into 3 18 ते 18 अस्ति किल 18 प्रत्येकं स्वरस्य 18 सवर्णाः सन्ति तेषां नाम एव सवर्णाः इत्युक्ते तेषाम् उच्चारणं समानं भवति ते एव सवर्णाः इत्युक्ते सिमिलर् वोवल्स् आङ्ग्लभाषायां तस्य अनुवादः एतावत् भवति सिमिलर् वोवल्स् अवगच्छन्ति किं सिमिलर् वोवल्स् अकारः अस्ति आकारः अपि अस्ति आकारः अकारः तेषां मध्ये किमस्ति सवर्णत्वम् अस्ति किमर्थं सवर्णत्वं तेषाम् उच्चारणस्थानं कण्ठः एव केवलं मात्रदृष्ट्या एव भेदः अस्ति किन्तु उच्चारणस्थानं तु कण्ठमेव अतः आकारः अकारः तेषां मध्ये सवर्णत्वम् अस्ति तद्वतेव अन्य सवर्णानाम् अकारस्य 18 सवर्णाः सन्ति तद्वतेव इकारस्य 18 सवर्णाः सन्ति उकारस्य अपि 18 सवर्णाः सन्ति अवगच्छन्ति स्पष्टं किम्
तद्वदेव अधः दत्तं पश्यतु अत्र वर्णाः वर्णाः स्वराः अस्ति नासिका कृत भेदः तत्तु अनुनासिका प्रथम अनुनासिका अनन्तरम् अनुनासिका अस्ति अत्र पश्यतु अननुनासिका कालकृत भेदः रस्वः दीर्घः प्लुतः अस्ति स्थानकृत भेदः उदात अनुदात स्वरित इति इदानीं पश्यतु अनुनासिका रस्वः उदातः चेत् तस्य दट् इस् नंबर 1 प्रथम किं भवति फर्स्ट टाइप सेकेंड टाइप अनुनासिका रस्वः अनुदातः सेकेंड टाइप थर्ड टाइप अनुनासिका रस्वः स्वरितः तद्वतेव अनुनासिका दीर्घ उदातः फोर्थ टाइप अनुनासिका दीर्घ अनुदातः फिफ्थ टाइप अनुनासिका दीर्घ स्वरितः सिक्स्थ टाइप तद्वतेव प्लुतः अपि 7 8 9 ते सर्वे अननुनासिका अनन्तरं नासिका अनुनासिका अनुनासिका रस्व उदातः 10th टाइप अनुनासिका रस्व अनुदातः 11th टाइप तद्वतेव कथं भवति 18 विभाजनं भवति 18 सवर्णाः सन्ति प्रत्येकं स्वरस्य अवगच्छन्ति आं महोदय अत्र पश्यतु अत्र एकम् उदाहरणं नीत्वा दत्तम् अकारः अननुनासिक अकारः अनुनासिक अकारः यदि स्थानभागात् कृत भेदः उदातः चेत् अ अस्ति तत्तु प्रथमभेदः प्रथमवर्णः द्वितीय अकारः रस्वः किन्तु अनुदातः अनन्तरम् अकारः अनुनासिक किन्तु स्वरितः तद्वदेव आकारः दीर्घ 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 अकारः अननुनासिक उदातः दीर्घ अकारः अनुदातः अननुनासिक अनुनासिक दीर्घ आकारः अननुनासिक स्वरितः तद्वतेव प्लुतः अपि प्लुत अकारः अननुनासिका प्लुत अकारः उदातः अननुनासिका प्लुत अकारः अनुदातः अननुनासिका प्लुत अकारः स्वरितः इति अनुनासिक दृष्ट्या नव भेदः अस्ति तद्वतेव नासिका दृष्ट्या अपि अत्र पश्यतु इति अस्ति किल नासिका अनुनासिका अकारः रस्वः उदातः अनुनासिका अकारः रस्वः अनुदातः अननुनासिका अकारः रस्वः स्वरितः तद्वतेव दीर्घस्यापि प्लुतस्यापि कथं भवति अत्र 18 सवर्णाः सन्ति अकारस्य अतः मागेशसूत्रे केवलम् अकारः एव अस्ति अकारात् इत्युक्ते 18 सवर्णानां ग्रहणं भवति इकारस्यापि अष्टानां सवर्ण अष्ट सवर्णानां ग्रहणं भवति अष्टानां सवर्णानां ग्रहणं भवति तद्वतेव उकारस्यापि अवगच्छन्ति आं महोदय इदानीं पश्यतु ऋ अनन्तरं पश्यामः अत्र एकारः अस्ति किल ए ओ ऐ औ एकारस्य कति सवर्णाः सन्ति वदतु 18 चिन्तयतु चिन्तयित्वा वदतु चिन्तनं कृत्वा वदतु एकारस्य कति सवर्णाः सन्ति एकारः रस्वः दीर्घः प्लुतः वा दीर्घः एकारस्य रस्व रूपम् अस्ति किल अस्ति किम् नास्ति महोदय यदि रस्वः नास्ति चेत् कति सवर्णाः सन्ति एकारस्य सिंपल मैथमेटिक्स एकारस्य रस्वः रस्वस्वरः नास्ति अतः पश्यतु अत्र रस्वः नास्ति अत्र किल पञ्चदश न पश्यतु अत्र रस्वः नास्ति चेत् अत्र 2 एव भवति
2 into 2 4 4 into 3 4 into 3 कत महोदय एकनिमिषं हम्म। ह्रस्वः नास्ति चेत् ह्रस्वः नास्ति दीर्घः चेत् प्लुतः अस्ति आम् आम् दीर्घः पुस्तकः एव अस्ति अत्र मम वर्ड फाइल पश्यति किम् आम् आम् हा, 12 महोदय 12 अत्र ह्रस्वः नास्ति चेत् अत्र 2 एव भवति 2 into 4 3 2 into 2 4 4 into 3 12 द्वादश सवर्णाः सन्ति अवगच्छति आम् महोदय एकारस्य द्वादश सवर्णाः तद्वदेव ऐकारस्य 12 एव तद्वदेव भवति ऐकारः इत्युक्ते ऐकारस्य ह्रस्वः नास्ति केवलं दीर्घः पुत्रः एव स्तः ऐ इत्युक्ते ऐ दीर्घः प्लुतः तेषाम् उदात्त अनुदात्त स्वरित इति स्वरदृष्ट्या भेदः अस्ति नासिकदृष्ट्या तेषाम् अनुनासिक इति भेदः अस्ति सो 2 into 2 4 4 into 3 12 तद्वदेव ओकारस्य औकारस्यापि ओकारस्य कति सवर्णाः 12 औकारस्यापि 12 एव अतः अत्र अकार इकार उकारस्य 18 सवर्णाः सन्ति प्रत्येकं स्वरस्य संयुक्तव्यञ्जनानां प्रत्येकं संयुक्तव्यञ्जनानामपि 18 सवर्णाः सन्ति अत्र पश्यतु ऋकारस्य इदानीं शृणोतु सम्यक् शृणोतु ऋकारः अस्ति किल ऋकारस्य कति सवर्णाः सन्ति 18 सवर्णाः सन्ति किन्तु लकारस्य प्रथमं लकारं पश्यामः अनन्तरं लकारस्य सवर्णं पश्यामः लकारस्य 12 किमर्थं 12 दीर्घस्वरः नास्ति इति दीर्घः नास्ति अतः 12 सवर्णाः सन्ति न इदानीं ऋकारस्य 18 लकारस्य 12 इदानीं शृणोतु अहं वदामि ऋकारः लकारः द्वयोः सवर्णत्वम् अस्ति द्वयोः सवर्णत्वम् अस्ति इति वार्तिककारः वदति कात्यायनी वररुचिः वार्तिककारं वररुचिम् इति वयं रटनं करोति कुर्मः किं पाठनात् कक्षात् पूर्वं सः वदति वार्तिककारः वदति ऋकारः लकारः तयोः सावर्ण्यत्वम् अस्ति इति वदति यदि तयोः सावर्ण्यत्वम् अस्ति ऋकारस्य कति सवर्णाः सन्ति ऋकार लकारयोः सावर्ण्यत्वम् अस्ति इति चेत् ऋकारस्य कति सवर्णाः सन्ति लकारस्य कति सवर्णाः सन्ति अवगच्छति मम प्रश्नम् एकवारं शृणोतु ऋकारस्य कति सवर्णाः सन्ति 18 लकारस्य 12 इदानीम् अहं वदामि ऋकार लकारयोः सावर्ण्यत्वम् अस्ति 30 ऋकारस्य 30 सवर्णाः सन्ति लकारस्यापि 30 सवर्णाः सन्ति 18 + 12 30 very good that's what I have given here you see now below note 1 likara doesn't have long form tasya dirghatvam nasti ऋकारा लिकारा are savarna according to a vartika vartikakara kah vartikakarah vararuchi tasya matena ऋकारः लिकारयोः सावर्ण्यत्वम् अस्ति अतः पश्यतु number of savarna letters of ऋकार is equal to 18 forms of ऋकार plus 12 forms of लिकार is equal to how much 30 तद्वदेव लिकारस्यापि लिकारस्य कति सवर्णाः सन्ति 12 plus 18 forms of ऋकार is equal to 30 right now इदानीं typing mistake va कुत्र
R 12 forms of R plus 18 forms kila. 18 forms of R. Okay, plus is after, don't confuse. 18 forms of R plus 12 forms of L. Astu Mahodaya. No typing mistake, huh? Then अत्र नोट 2 पश्यतु. नोट 2 किमस्ति? नौ इदानीम् एकं प्रश्नं पृच्छामि. सवर्णाः इति उक्ते किं वदतु? सवर्णविषये सिमिलर बबल्स. What do you mean by similar vowels? उच्चारणं समानं भवति इति. इति उक्ते किम्? अहं न जानामि, वदतु. स्वरः उच्चारणस्थानं समानम् अस्ति चेत् तत् सवर्णाः इति भविष्यति. उच्चारणस्थानं समानः अस्ति चेत् पश्यतु, पाणिनि महर्षिणा एकं सूत्रम् उक्तं सवर्णविषये. तुल्यास्य प्रयत्नं सवर्णम् इति एकं सूत्रमस्ति. अष्टाध्यायमध्ये. अष्टाध्यायम् अस्ति. प्रथमपादे प्रथमपादे अस्ति. तुल्यास्य प्रयत्नं सवर्णम्. तस्मिन् विषये अपि चर्चां कुर्मः अनन्तरम्. अत्र केवलम् अर्थः एव जानन्तु, अर्थमेव जानन्तु. तुल्यास्य प्रयत्नं, तुल्य इत्युक्ते सिमिलर्, समानम्. आस्य इत्युक्ते उच्चारणस्थानं. यदि उच्चारणस्थानं तथा प्रयत्नम् इत्युक्ते किम्? एफर्ट्, राइट? एफर्ट्. The letters having similar place of pronunciation and effort is called savarna. It's said to have savarnatvam. Akarasya uchcharanasthanam kim? Akarasya कण्ठः. कण्ठः. अकारः कण्ठः. आकारस्य उच्चारणस्थानं किम्? कण्ठः. तदपि कण्ठः. समानत्वम् अस्ति. समानस्थानात् एव उच्चारणं भवति. अकारस्य आकारस्य अपि प्लुत आकारस्य अपि. प्रयत्नः अपि समानमेव. प्रयत्नविषये अनन्तरं चर्चां कुर्मः. प्रयत्नविषये किञ्चित् वक्तव्यम्, अनन्तरं वदामि. प्रयत्नः इत्युक्ते एफर्ट् अपि समानं, प्रयत्नमपि समानम् अस्ति. कण्ठः उच्चारणस्थानं, प्रयत्नमपि समानम् अस्ति. अतः अकारः दट् इस् ह्रस्व अकारस्य दीर्घ अकारस्य मध्ये सवर्णत्वम् अस्ति. तद्वदेव प्लुत अकारस्य अपि उदात्त अनुदात्त स्वरित अनुनासिक तेषां मध्ये सवर्णत्वम् अस्ति किल? आं महोदय. इदानीं वदतु, अकारस्य इकारस्य मध्ये सवर्णत्वम् अस्ति वा नास्ति वा? नास्ति. किमर्थं नास्ति? स्थानं भिन्नमस्ति इति कारणेन. भिन्नस्थानानि. अकारः तु कण्ठः, इकारः तालु. अतः ते सवर्णाः न सन्ति. असवर्णाः इति, न सवर्णाः, असवर्णाः. dissimilar letters, right? Okay. Now ai एकारस्य उच्चारणस्थानं किम्? कण्ठतालु. एतयोः कण्ठतालु. ऐकारस्य उच्चारणस्थानं किम्? कण्ठतालु. तदपि कण्ठतालु. एकारः अपि कण्ठतालु, ऐकारः अपि कण्ठतालु एव. तस्य उच्चारणमपि कण्ठतालु. इदानीं वदतु, एकारः ऐकारः तयोः मध्ये सवर्णत्वम् अस्ति वा नास्ति वा? नास्ति. महोदय. नास्ति. किमर्थं नास्ति? ते मिश्रस्वराः. ते मिश्रस्वराः एव. तर्हि किमर्थं सवर्णत्वं नास्ति तेषां मध्ये?
प्रयत्न स्थानं समानमेव, प्रयत्नमपि समानः एव। किमर्थं समानः? ते संयुक्तस्वराः इति कारणेन। संयुक्तस्वरः कः सम्बन्धः? संयुक्तस्वरः अस्ति चेत् किं भवति? तेषाम् उच्चारणस्थानम् आरम्भे एकत्र भवति, समापनसमये अन्यत्र भवति इति कारणेन। कापि समस्या नास्ति, भवतु, अस्तु। किमर्थं समानत्वं नास्ति? एकारस्य कण्ठतालु ऐकारस्यपि कण्ठतालु सवर्णत्वं भवितव्यमेव किल? आम् सत्यं, किन्तु तस्य शब्दस्य समानत्वं नास्ति किल? कुत्र समानत्वं नास्ति? ये इति अस्ति एकत्र अस्ति, ऐ इति अन्यत्र अस्ति, किन्तु स्थले एव आरम्भः भवति तस्य उच्चारणं। किन्तु यदा वयम् उच्चारणं समापयामः तदा भिन्नस्थाने भवति किल? न तालु एतयोः कण्ठतालु एव, कण्ठादारभ्य तालुनः पर्यन्तमेव किल? आं सत्यं महोदय। किमर्थं समानत्वं नास्ति तयोः मध्ये? प्रश्नस्य उत्तरं, अस्य प्रश्नस्य उत्तरं नास्ति। एवं वा? अस्य उत्तरस्य प्रश्नं स्पष्टरूपेण दातुं न शक्यते। अस्य प्रश्नस्य उत्तरं अत्र पश्यतु, मागेश्वरसूत्रात् एव अवगन्तुं शक्यते। कथम्? अत्र ए ओ ऐ औ इति ए ऐ इति तेषां किं वदामि, it is specified, both are specified here separately. पृथक् कथनम् अस्ति, ए अपि अस्ति ऐकारः अपि अस्ति। यदि सवर्णः चेत् ऐकारकथनं नास्ति किल, न आवश्यकं किल? यदि एकारः ऐकारः तयोः सवर्णत्वम् अस्ति चेत् केवलम् एकारस्य अथवा ऐकारस्य कथनमेव पर्याप्तं। किमर्थम् एकारस्य अपि ऐकारस्य अपि द्वयोः कथनं किमर्थम् आवश्यकं? न आवश्यकं, राइट? Understand? Don't follow me? No, we understood. See, if A and I are savarna, right, it is enough to mention A or it is enough to mention I. Why should Panini Maharishi mention both? Not Panini Maharishi. In fact, this was revealed by Maheshwara, Lord Shiva. Yes. Similarly, O and Au, if they are savarna, then it is enough to mention O or Au. Both need not be mentioned. Therefore, Maheshwara Sutrani eva pramanam asti tasmin vishaye. Ekara aikara yogo savarnatvam nasti. Tadvateva okara aukarasya aukara yogo api savarnatvam nasti. Tad vishaye Sutram eva pramanam. Avagachati. Avagachavah. एकारः ऐकारः यद्यपि तेषाम् उच्चारणस्थानं तथा प्रयत्नः अपि समानौ भवतः, तथापि सवर्णत्वं नास्ति। तद्वदेव ओकार औकारयोः। Okay, understand? Yes. Yes. Please note. Therefore, that is what I have written here in the note number 2. All these things are basic things you need to note. A, I, O do not have short forms. That we know. A and I are not savarna letters. I have mentioned very specifically. Even though Edaitoko Kantatalu, Tesha Uchcharanasthanam, Kanta Oshtau, Kanta Kantatalu, प्रयत्नः अपि समानः, किन्तु ते सवर्णाः न।
तद्वदेव ओकार औकारयोः, they are not savarna letters. If they are savarna, then what will happen? How many savarna letters ekara will have? Suppose if a and I are savarna. 2. Huh? No. If a and I are savarna to each other, how many savarna letters of ekara would be there? 24, right? 12 plus 2, 24. 12 plus 12, yes. right? But it is only 12, not 24. Therefore, we know they are not savarna. Understand? Spashtamasti किं कथानि? आं महोदय। स्पष्टमस्ति। Very good. Okay. इदानीं वदतु, यदि कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्यते। यदि क्लिष्टः अस्ति चेत् अपि वदतु। स्पष्टं नास्ति चेत् कृपया पृच्छतु। स्पष्टमस्ति, किन्तु तस्य उत्तरमेव नास्ति इति भवान् पूर्वमेव उक्तवान्। तत्तु मागेश्वरसूत्रमेव प्रमाणं। तस्य प्रश्नस्य उत्तरं नास्ति, सूत्रमेव प्रमाणं, तस्य प्रमाणं। सूत्रं स्पष्टतया वदति, एकारः ऐकारः ए ओम् ऐ औ इति सूत्रे अस्ति। अतः तेषां सवर्णत्वम्, यदि सवर्णत्वम् अस्ति चेत् किमर्थं द्वयोः कथनं भवति? यदि अत्र पश्यतु, मागेश्वरसूत्रे अकारः एव अस्ति। अकारस्य सवर्णवर्णः अस्ति अत्र न अस्ति। अत्र स्पष्टतया कथनं नास्ति, किन्तु वयं जानीमः अकारस्य इत्युक्ते तेषाम् 18 सवर्णाः अपि भवति इति वयं जानीमः, किन्तु केवलम् अकारस्य एव अस्ति, आकारस्य नास्ति। दीर्घप्लुत आकारस्य कथनं नास्ति? तद्वदेव एकारस्य अपि, एकारः अस्ति ऐकारः अस्ति। यदि तयोः मध्ये सवर्णत्वम् अस्ति चेत् केवलम् एकारस्य कथनम् एव आवश्यकं, पर्याप्तम्। ऐकारस्य कथनं किमर्थं न आवश्यकं किल? किन्तु अस्ति। अतः तेषां मध्ये सवर्णत्वं नास्ति इति वयं ज्ञातुं शक्यते, अस्माभिः ज्ञातुं शक्यते। अवगच्छति? इदानीं पश्यतु, इति तदेव अत्र दत्तम्। उदात्त आदीनां स्पष्टप्रतिपत्तये ते इत्थं संगृह्य प्रदर्श्यन्ते। एतद् दृष्टम्, अस्माभिः दृष्टम्, इदानीमेव दृष्टम्। उदात्त अनुनासिकाः, रस्वस्वरः, under rasvaswaraha you can see 6 plus 6 plus 6, 18 are there. Okay, this we have seen. Okay, next one. अयोगभागः। अयोगभागः इत्युक्ते अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः इति अयोगभागः। तेषां कथनं नास्ति मागेश्वरसूत्रे। मागेश्वरसूत्रे नास्ति, केवलम् अनुस्वारः, अनुनासिका एव अस्ति। अनुनासिका लण्, तत्र एव अनुनासिका अकारः एव अस्ति। तत्तु इत् संज्ञा भवति। तस्मिन् विषये अपि अनन्तरं चर्चां कुर्मः। इदानीं पश्यतु, व्यञ्जनानि विषये वर्गीयव्यञ्जनानि कति वर्गीयव्यञ्जनानि? 50 वर्गीयव्यञ्जनानि। अवर्गीयव्यञ्जनानि तु 8 इति दृष्टम् एव। अत्र पश्यतु, मृदुव्यञ्जनानि। मृदुव्यञ्जनानि इत्युक्ते किं? साफ्ट् कान्सोनेन्ट्स्। मृदुव्यञ्जनानि इत्युक्ते साफ्ट् कान्सोनेन्ट्स्। तस्य अल्पाक्षर कथं भवति? हश् इति प्रत्याहार रूपेण मृदुव्यञ्जनानां कथनं संक्षेपरूपेण तेषां कथनं भवति। हश् इत्युक्ते मृदुव्यञ्जनानि, खर् इत्युक्ते कर्कशव्यञ्जनानि, कर्कश अथवा कठोर समानमेव, कर्कशव्यञ्जनानि, हार्ड् कान्सोनेन्ट्स्। मृदुव्यञ्जनानि एकैकस्यापि वर्गस्य अन्तिमाः 3 वर्णाः, third letter of all the classes, fourth letter of all the classes, fifth letter of all the classes, यारलव इति पञ्चवर्णाश्च मृदुव्यञ्जनानि भवति। ते वर्णाः एव अश् इति प्रत्याहारान्तर्गताः भवन्ति। अश् प्रत्याहारे अन्तर्गताः भवन्ति ते एव। अतः मृदुव्यञ्जनानां प्रत्याहाररूपेण, अश् प्रत्याहाररूपेण वक्तुं शक्यते। तद्वत् एव कर्कशव्यञ्जनानि। कर्कश इत्युक्ते कर्।
आद्यौ द्वौ वर्णौ वर्गस्य आद्यौ द्वौ वर्णौ ख ख छ छ ठ ठ त त प प श श स इति त्रयः ऊष्मवर्णाः कर्कशव्यञ्जनानि सन्ति। ते वर्णाः खर् प्रत्याहारान्तर्गताः भवन्ति। खर् प्रत्याहारे तेषां गणनं भवति। कर् इति युक्ते कर्कशव्यञ्जनानि कठोरव्यञ्जनानि। इदानीं स्थानानि स्थानानि स्थानविषये वयं अस्माभिः चर्चां कृतं। प्रयत्नविषये चर्चां करणीया, किन्तु अत्र समयः नास्ति। यदि समयः मिलति चेत् तस्मिन् विषये चर्चां कुर्मः। किन्तु एतत् ज्ञातव्यं, सवर्णाः चेत् सवर्णाः के इति युक्ते सवर्णत्वं किम् इति युक्ते उच्चारणस्थानं तथा प्रयत्नाः समानः भवति चेत् सवर्णत्वम् अस्ति इति ज्ञातव्यम्। प्रयत्नानाम् अपि विभागः सन्ति। तस्मिन् विषये यदि समयः अस्ति चेत् अनन्तरं तेषां चर्चां कुर्मः। अत्र पश्यतु, उच्चारणस्थानविषये अकारस्य तथा कवर्गस्य विसर्गस्य उच्चारणस्थानं कण्ठः, अतः कण्ठ्यः इति। कण्ठ्यः इत्युक्ते गट्टुरल्स्। एतदेव सूत्ररूपेण दत्तं महर्षिणा, अकुगविसर्जनीयानां कण्ठः इति। इकारः अस्ति इ इ इ, तथा चवर्ग यकारः अस्ति अन्तस्थः, शकारः ऊष्मवर्णः शकारः अस्ति। इचु यशानां तालु, तद्वदेव ऋटुरसानां मूर्धा, लुतुलसानां दन्ताः। उ पु पु इति युक्ते पवर्गाः। उ पु उपध्मान्याम् इति युक्ते अर्धविसर्गस्य नाम एव उपध्मानीयः, तेषाम् उच्चारणस्थानम् ओष्ठौ। ञामगाणानां प्रत्येकं वर्गस्य पञ्चमवर्णाः अनुनासिकाः, तेषाम् उच्चारणस्थानं नासिका। ञामगाणानां नासिका च। ये ऐ एदैतोः कण्ठतालु, ओदौतोः कण्ठोष्ठं। वकारस्य उच्चारणस्थानं दन्त ओष्ठं। जिह्वामूलीयस्य उच्चारणस्थानं जिह्वामूलं मूल्यं। मूल्यम् इत्युक्ते रूट् आफ् द टङ्ग्। अनुस्वारस्य उच्चारणस्थानं कथं भवति? अनुस्वारः उच्चारणस्थानं नासिका भवति। नासिका नासिका अनुस्वारः इति दृष्टम्। एतदेव स्थानविषये चर्चा। यदि संशयः अस्ति चेत् कृपया पृच्छतु। एकवारं पुनस्मारणं कर्तुम् एतत् सामग्रीं प्रेषयितुं शक्यते वा? सम्यक्, अहं प्रेषयामि। एतद् डाक्युमेण्ट् अस्ति किल सन्धिविषये, मम डाक्युमेण्ट् अपि प्रेषयामि, एतदपि अहं प्रेषयामि। अस्तु महोदय। एतत् पर्यन्तम् अस्माभिः बेसिक्स् फण्डमेण्टल्स् विषये चर्चा कृता। श्वः संहिताविषये सन्धिविषये चर्चारम्भं कुर्मः। श्वः सन्धि इत्युक्ते किं? द्वयोः वर्णयोः मेलनं। मेलनम् इत्युक्ते यदि द्वयोः वर्णयोः अतिशयं प्राक्सिमिटि भवति चेत् तदा किञ्चित् परिवर्तनं भवति, तदेव सन्धि इति नाम्ना ज्ञायते। सन्धिः अथवा संहिता इति। संहिता एव टेक्निकल् नेम्। पाणिनिमहर्षिणा संहिता इति एव उक्तं, न सन्धिः। किन्तु लौकिकभाषायां सन्धिः इति नाम्ना ज्ञायते। किन्तु अष्टाध्याय्यां संहिता इति नाम एव पाणिनिमहर्षिणा उपयोगं कृतं, नाम एव कृतं। संहिता इत्युक्ते सन्धिः एव। श्वः संहिताविषये वयं चर्चारम्भं कुर्मः। तदेव सन्धिप्रकरणं। पञ्चसन्धिः अस्ति किल? I think in your syllabus panchasandhi is there. So सन्धिप्रकरणविषये
Charcham kurmah. Topic of Sandhi. What is Sandhi? The close proximity of letters is called Sandhi. This document is I prepared. I'll send you this document after I explain this. Sandhi is a very big topic, and your syllabus covers Pancha Sandhi. I'm not sure how would you be able to pick up all the Sandhi, but you have to be ready to come with me. You have to pick up the pace. Are you ready? Yes, Mahodaya. Because we don't have time. This only how many hours? 15 hours, I think. 15 hours are given for all the topics. Very difficult. Pancha Sandhi, that Sandhi itself, I have taken for more than 50, 60 classes. Sandhi alone. And you are asking me to complete in 15 classes. How is it possible? Not 15 classes. 15 class not for Sandhi. 15 class for Sandhi, for Karaka, for Stri Pratyaya and Samasa. It's impossible. Huh? And just now only we are learning the fundamentals also. So what I will do is I will have to push you. Okay, you have to come with me. Sure, Mahodaya. We'll Yes. try. So you have to pick up, and I'll give materials, exercise. You can try. Okay. So, Mahodaya, Ah. निवेदनं वदतु. इदानीं श्वः सन्धिविषये पाठयामि इति उक्तवान् किल? तेषां सूत्राणि सर्वं कानि नो चेत् कानि इति वक्तुं शक्यते वा? अद्य एव वयम् आवां कण्ठस्थं कृत्वा श्वः आगच्छामः तर्हि श्वः यदा भवान् वदति अस्माभिः शीघ्रम् अवगन्तुं शक्यते किल? ओके, एकनिमिषम्. अहम् एकं डाक्युमेण्ट् दर्शयामि. तस्मिन् डाक्युमेण्ट् मम सर्व मुख्य सन्धि नियमाः सन्ति. सूत्रमपि अस्ति. डाक्युमेण्ट् पश्यति किं? मम PDF. इदानीं सन्धि प्रकरणम् इति अस्ति. न एकनिमिषं. PDF डाक्युमेण्ट् पश्यति. संहितैकपदे नीत्या अस्मिन् विषये वयं श्वः चर्चां कुर्मः. अत्र पश्यतु, क्रमेण सर्वे सन्धि नियमाः अत्र दत्ताः. अत्र अन्तिमकालमस्ति किल, तदेव सूत्रं. पाणिनि सूत्रमपि अस्ति, सूत्रसङ्ख्या अपि अस्ति. अकस्सवर्णे दीर्घः 6101. वयं कण्ठस्थं कृत्वा आगच्छामः. इको यन चि 6177. आद् गुणः वयं पश्यामः. सूत्रम् अपि अष्टाध्याय्यां सूत्रमस्ति. तस्मिन् विषये अपि चर्चां कृत्वा सन्धि विस्तरेण पश्यामः श्वः. अत्र अस्मिन् डाक्युमेण्ट् स्वरसन्धिः अस्ति, व्यञ्जनसन्धिः अपि अस्ति, विसर्गसन्धिः अपि अस्ति. सर्वे सन्धि नियमाः सन्ति. एतदेव अलम्. अहं प्रेषयामि. श्वः कक्षा अस्ति वा? नास्ति, किन्तु अस्माभिः सोमवारं पश्यामः, पुनर्मिलामः. इदानीं शान्तिपाठं कृत्वा समापयामः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शान्तिः शान्तिः शान्तिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. धन्यवादः. I am trying to teach as much as I can, and I don't know. I'm trying to do my best. If any doubts, anything is you want to, please ask me. You put your full effort, and I don't know why other students are not turning up. Anyway, see, Sanskritam is Sanskriti. It creates good samskaras. It's very important. It teaches a lot of values. This is called inbuilt values. The language itself cultivates good mind, good thoughts. It's a different called Deva Bhasha. It is very fortunate to study the Deva Bhasha.
Not that all are privileged or all have the opportunity or they have the inclination to study the Deva Bhasha. Only a fortunate few will get this opportunity to study. That interest has to come. The interest, either it comes naturally or because you have chosen the degree you are studying, whatever it may be. For me, the interest is there naturally. That is why I am studying. You know, my basically, okay, let me stop the recording.